ॐ लक्ष्मीशो भुवनत्रये निवसतो देवान् मनुष्योरगान् स्थातुं करुणानिधिः करुणया मार्ताण्डवंशे ययौ कौसल्या निजगर्भसम्भवभृते जन्मस्य साधारणे जाते श्रीरघुनायकस्य जननं देयादिदं मङ्गलम् वैदेही वदनाभिलाषणयुतं कामं सकामं कृतं विख्यातं भुवनत्रयं हरधनुर्भग्नीकृतं लीलया विश्वामित्रपराशरादिमुनिभिस्तत्सन्निधानाञ्चितं सीताराघवयोर्विवाहसमये देयादिदं मङ्गलम् उत्फुल्लामलनीलवारिजदलश्यामोन्नतं कोमलं पार्वत्या च महेश्वरेण च शिरश्लाघीकृतं सर्वदा शापाप्तिर्वरगौतमस्य वनिता शैला सुशीला कृता दम्पत्योरिह वामभागजनितं देयादिदं मङ्गलम् श्रीरामं जनकात्मजासुरगुरुं प्रत्यन्मुखं प्राङ्मुखं दोर्भ्यामञ्जलिमञ्चितैश्च वनिता मा पूर्वमुक्ताफलैः नानारत्न विराजमानकलशैरानीयतं सागरात् सीताराघवयोर्विवाहसमये देयादिदं मङ्गलम् कल्याणं कमनीयकोमलकरैरार्द्राक्षतारोपणं कन्यादानपुरःसरं सुरगुरोर्विप्राशिषानुग्रहम् बाह्वोः कङ्कणबन्धनं दशगुणं माङ्गल्यसूत्रान्वितं सीताराघवयोर्विवाहसमये देयादिदं मङ्गलम् जानक्याः कमलामलाञ्जलिपुटे याः पद्मरागायिताः न्यस्ता राघवमस्तके च विलसत्कुन्दप्रसूनायिताः स्रस्तास्यामलकायकान्तिकलिता या इन्द्रनीलायिताः मुक्तास्ताः शुभदा भवन्तु भवतां श्रीरामवैवाहिका तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि श्रीरामपत्नी जनकस्य पुत्री सीताङ्गना सुन्दरकोमलाङ्गी श्रीविष्णुपत्नी भुवनैकमाता वधूवराभ्यां वरदा भवन्तु इति सीतारामविवाहलग्नाष्टकाः।